गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रावस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन् नोतिभिः सीदसादानम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामावित्र्यावतु सच्चिदानन्दाय विद्महे गुरुश्रेष्ठाय धीमहि तन्न श्रीगुरुः प्रचोदयात्। श्रीमहागणाधिपतये नमः। श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। वेदवातस्य वर्तनिमुरोर्रुष्वस्य बृहतः वेदाये अध्यासाते श्रीवेदपुरुषाय नमः। आचम्य केशवाय स्वाहा, नारायणाय स्वाहा, माधवाय स्वाहा, गोविन्दाय नमः, विष्णवे नमः, मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, संकर्षणाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, अधोक्षजाय नमः, नारसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, श्रीकृष्णाय नमः, श्रीकृष्णपरब्रह्मणे नमो नमः। प्रणवस्य परब्रह्म ऋषिः परमात्मा देवता दैवी गायत्री छन्दः प्राणायामे विनियोगः। उमापूज्योतिरसोमृतं ब्रह्म भूर्भुवस्सुवरों मम उपात्त समस्तदुरितक्षयद्वार श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थं शुभे शोभने मुहूर्ते श्रीमहाविष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे श्रीशैलस्य ईशान्यप्रदेशे गङ्गागोदावर्योर्मध्यदेशे समस्तदेवता गोब्राह्मणहरिहरचरणसन्निधौ अस्मिन् वर्तमानव्यावहारिकचान्द्रमानेन प्रभवादिषष्टिसंवत्सराणां मध्ये श्रीमत्शोभकृत्नाम संवत्सरे दक्षिणायने शरदृतौ आश्वयुजमासे शुक्लपक्षे सप्तम्यां शुभतिथौ स्थिरवासरे पूर्वाषाढानक्षत्रे सुकर्मयोगे गर उपरि वणिजकरणे एवं गुणविशेषणविशिष्टायाम् अस्यां शुभतिथौ हस्तानक्षत्रे कन्याराशौ जातानां भारद्वाजसगोत्रोद्भवानाम् अस्मत्सद्गुरूणां श्री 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 गणपतिसच्चिदानन्दस्वामीजी पूज्यपादानां चित्तानक्षत्रे तुलाराशौ जातानां भारद्वाजसगोत्रोद्भवानाम् अस्मद्गुरूणां श्री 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 दत्तविजयानन्दतीर्थस्वामी श्रीचरणानां भारद्वाजसगोत्रोद्भवस्य उत्पलवंशोद्भवस्य रवीन्द्रनाथशर्मनामधेयस्य धर्मपत्न्याः शैलजानाम्याः उभयोर्गर्भसिन्धुजातस्य कुमारस्य भरद्वाजरघुनाथशर्मनामधेयस्य धर्मपत्न्याः चन्दनानाम्याः उभयोर्गर्भसिन्धुजातस्य कुमारस्य शङ्करदत्तात्रेय इक्ष्वाक्वेदवित्नामधेयस्य द्वितीयगर्भसिन्धुजातायाः कुमार्त्याः धनिष्ठानक्षत्रे जातायाः सहकुटुम्बस्य
हरितसगोत्रोद्भवस्य मल्लागुण्डलवंशोद्भवस्य रेवती नक्षत्रे मीनराशौ जातस्य सुब्बरामय्य शर्मनामधेयस्य धर्मपत्न्याः आश्लेषा नक्षत्रे कर्काटकराशौ जातायाः पार्वतम्मनाम्याः सह कुटुम्बस्य हरितसगोत्रोद्भवस्य रोहिणी नक्षत्रे वृषभराशौ जातस्य रवितेजनामधेयस्य धर्मपत्न्याः पूर्वफल्गुनी नक्षत्रे सिंहराशौ जातायाः मौनिकानाम्याः सह कुटुम्बस्य पराशरगोत्रोद्भवस्य पुनर्वसु नक्षत्रे मिथुनराशौ जातस्य वेङ्कटेश्वरप्रभुनामधेयस्य धर्मपत्न्याः मृगशिरा नक्षत्रे मिथुनराशौ जातायाः नीलकमलनाम्याः उभयोः द्वितीयगर्भसिन्धु जातायाः कुमार्याः उत्तराषाढा नक्षत्रे मकरराशौ जातायाः नेहानाम्याः सह कुटुम्बस्य हरितसगोत्रोद्भवस्य मल्लागुण्डलवंशोद्भवस्य चित्तानक्षत्रे कन्याराशौ जातस्य बालसुब्रह्मण्यशर्मनामधेयस्य धर्मपत्न्याः पुष्यमी नक्षत्रे कर्काटकराशौ जातायाः पुष्पवदम्मनाम्याः सह कुटुम्बस्य भारद्वाजसगोत्रोद्भवस्य पूर्वाषाढा नक्षत्रे धनुर्राशौ जातस्य विवेकनामधेयस्य धर्मपत्न्याः पुष्यमी नक्षत्रे कर्काटकराशौ जातायाः दीपानाम्याः उभयोः गर्भसिन्धु जातस्य कुमारस्य चित्तानक्षत्रे तुलाराशौ जातस्य रिद्धिनामधेयस्य सह कुटुम्बस्य काश्यपसगोत्रोद्भवस्य उत्तराषाढा नक्षत्रे मकरराशौ जातस्य नवीन्नामधेयस्य धर्मपत्न्याः पुनर्वसु नक्षत्रे मिथुनराशौ जातायाः श्वेतानाम्याः उभयोः गर्भसिन्धु जातस्य कुमारस्य विशाखा नक्षत्रे वृश्चिकराशौ जातस्य स्तोभित्नामधेयस्य सह कुटुम्बस्य हरितसगोत्रोद्भवस्य श्रीरामचन्द्रमूर्तिनामधेयस्य धर्मपत्न्याः जयश्री सुब्बलक्ष्मीनाम्याः सह कुटुम्बस्य कौशिकसगोत्रोद्भवस्य सुरेशशर्मनामधेयस्य सह कुटुम्बस्य हरितसगोत्रोद्भवस्य विश्वनाथशर्मनामधेयस्य सह कुटुम्बस्य क्षेमस्थैर्यधैर्यवीर्यविजय अभय आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थम् धर्मार्थकाममोक्ष चतुर्विध फलपुरुषार्थसिद्ध्यर्थम् आदित्यादिनवग्रहेषु ये ये ग्रहाः अरिष्टस्थानेषु स्थिताः तेषां ग्रहाणाम् अत्यन्तशुभ एकादशस्थानफल अवाप्त्यर्थम् आदित्यादिनवग्रहेषु ये ये ग्रहाः शुभस्थानेषु स्थिताः तेषां ग्रहाणाम् अत्यन्त आनुकूल्यतासिद्धिद्वारा नवग्रहप्रसादसिद्ध्यर्थम् विशेषतः इह जन्मनि पूर्वजन्मनि जन्मजन्मान्तरेषु रहस्यप्रकाशे च मनोवाक्कायकर्मभिः ज्ञानतः अज्ञानतः सकृत असकृत्कृतानां सम्भावितानां समस्तदुरितानाम् उपशान्तिद्वारा महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी चण्डिका परदेवतायाः प्रसादसिद्ध्यर्थम् महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी चण्डिका परदेवता प्रीत्यर्थञ्च संकल्पित प्रकारेण नवरात्रि महोत्सवाख्ये कर्मणि सिद्धकुंजिका स्तोत्र सहित नवचंडी पारायणांगत्वेन सप्तमदिवस सप्तमपारायणं करिष्ये। प्रयातपाणिशरणं प्रपद्ये स्वस्ति संबाधे श्वभाजन्नो अस्तु। श्री महागणाधिपतये नमः। श्रीमात्रे नमः। మనం ప్రతిరోజు నవరాత్రులను పురస్కరించుకొని చేస్తున్నటువంటి నవచండీ పారాయణలో ఈరోజు 7వ రోజుకి ప్రవేశించాము. ఈరోజు చాలా విశేషమైనటువంటి లలితా పరాభట్టారిక మహాత్రిపుర సుందరి అమ్మవారి అవతారం. ఈరోజు అందరూ కూడా మనస్సులో అమ్మవారిని ఒక్కసారి ప్రార్థన చేసుకొని ఉన్నటువంటి కష్టాలన్నీ కూడా దూరం అయిపోవాలి అని అమ్మవారిని ప్రార్థించండి. ఇప్పుడు పారాయణలో భాగంగా మొట్టమొదట సిద్ధకుంజికా స్తోత్రం ప్రారంభమవుతోంది. అందరూ కూడా కుంజికాయై నమః అని మనసులో అనుకుంటూ స్తోత్రాన్ని వింటూ ఉండండి. అస్య శ్రీ కుంజికా స్తోత్ర మహామంత్రస్య సదాశివర్షిః అనుష్ఠుప్ఛందః శ్రీ త్రిగుణాత్మికా దేవత ఐం బీజం హ్రీం శక్తిః క్లీం కీలకం యజమానస్య సర్వాభీష్ట సిద్ధ్యర్థే పారాయణే వినియోగః
शिव उवाच शृणुदेवि प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमम् येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत् न कवचन्नार्गळास्तोत्रम् कीलकं न रहस्यकं न सूक्तन्नापि ध्यानं च नन्यासो न च वार्चनम् कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत् अतिगुह्यतरं देवि देवानामपि दुर्लभं गोपनीयं प्रयत्नेन स्वयोनिरिव पार्वती मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठमात्रेण संसिध्येत् कुञ्जिकास्तोत्रमुत्तमम् नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिनी नमः कैटभहारिण्यै नमस्ते महिषार्दिनी नमस्ते शुम्भहन्त्र्यै च निशुम्भासुरघातिनी जाग्रतं हि महादेवि जपं सिद्धं कुरुष्व मे ऐङ्कारी सृष्टिरूपायै ह्रीङ्कारी प्रतिपालिका क्लीङ्कारी कामरूपिण्यै बीजरूपे नमोऽस्तु ते चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्छेचाभयदा नित्यं नमस्ते मन्त्ररूपिणी धां धीं धूं धूर्जटेः पत्नी वां वीं वूं वागधीश्वरी क्रां क्रीं क्रूं कालिका देवी शां शीं शूं मे शुभं कुरु हुं हुं हुङ्काररूपिण्यै जं जम्भनादिनी भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्यै ते नमो नमः पां पीं पूं पार्वती पूर्णा खां खीं खूं खेचरी तथा सां सीं सूं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे ओम श्री कुञ्जिकायै नमो नमः इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती यस्तु कुञ्जिकया देविहीनां सप्तशतीं पठेत् न तस्य जायते सिद्धिररण्ये रोदनं यथा श्रीरुद्रयामले गौरीतन्त्रे शिवपार्वती संवादे कुञ्जिकास्तोत्रं समाप्तं జగదంబార్పణమస్తు. చండీ సప్తశతి పారాయణ ప్రారంభమవుతుంది. మనం నవచండీ పారాయణ ఎందుకు చేస్తున్నామంటే ఈ నవరాత్రుల్లో భాగంగా 9 రోజులు ఒక్కొక్క రోజు ఒక్కొక్క అమ్మవారి స్వరూపం ఉంటుంది. ఆ స్వరూపాన్ని ఉద్దేశించి రోజుకొక పారాయణ చొప్పున 9 పారాయణల్ని మనం సంకల్పించుకున్నాం. ఈరోజు లలితా అమ్మవారి స్వరూపం కాబట్టి అందరూ మనస్సులో లలితాయై నమః అనుకుంటూ చండీ పారాయణ వింటూ ఉండండి. अस्य श्री सप्तशती स्तोत्रमाला मंत्रस्य ब्रह्म विष्णु रुद्रारुषयः गायत्रीष्णिगनुष्टुप् छन्दांसि श्री महाकाली महालक्ष्मी महासरस्वत्यो देवताः नन्दा शाकम्भरी भीमा शक्तयः रक्तदन्तिका दुर्गा भ्रामर्यो बीजानि अग्निवायुसूर्यस्तत्त्वानि ऋग्यजुस्सामवेदाध्यानानि मम यजमानस्य सर्वकामना सिद्धये श्री महाकाली महालक्ष्मी महासरस्वती प्रसाद सिद्ध्यर्थे पारायणे विनियोगः. ध्यानं खड्गं चक्रगदेषु चापपरिघाञ्चूलं भुषुण्डीं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौत्स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् अक्षस्रक्परशु गदेषु कुलिशान् पद्मं धनुः कुण्डिकां दण्डं शक्तिमसिञ्च चर्मजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च दधतीं हस्तैः प्रवालप्रभां सेवे सैरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थितां घण्टाशूलहलानि शङ्खमुसले चक्रं धनुस्साजकान् हस्ताब्जैर्दधतीं घनान्तविलसच्छीतां शुतुल्यप्रभां गौरीदेहसमुद्भवान्तर्जगतामाधारभूतां महा पूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम्. अस्य श्री प्रथमचरित्रस्य ब्रह्मा ऋषिः गायत्री छन्दः श्री महाकाली देवता नन्दजा शक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वं ऋग्वेदस्वरूपं श्री महाकाली प्रीत्यर्थे धर्मार्थे जपे विनियोगः. ब्रह्मऋषये नमः. शिरसि गायत्री छन्दसे नमः. मुखे श्री महाकाली देवतायै नमः. हृदये नन्दजाशक्त्यै नमः. दक्षिणस्तने रक्तदन्तिका बीजायै नमः. वामस्तने अग्नितत्त्वाय नमः.
नाभौ न्यसेत् खड्गं चक्रगदेषु चापपरिघाञ्चूलं भुषुण्डीं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौत्स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम्। ॐ नमश्चण्डिकायै। ऐं मार्कण्डेय उवाच सावर्णिस्सूर्यतनयो यो मनः कथ्यतेष्टमः निशामयतदुत्पत्तिं विस्तराद्गदतो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयो रवेः स्वारोचिषेऽन्तरे पूर्वं चैत्रवंशसमुद्भवः सुरथो नाम राजा भूत्समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजाः पुत्राणि वौरसान् बभूवुश्शत्रवो भूपाः कोलाविध्वंसिनस्तदा तस्य तैरभवद्युद्धमतिप्रबलदण्डिनः न्यूनैरपि सुतैर्युद्धे कोलाविध्वंसिभिर्जितः ततः स्वपुरमायातो निजदेशाधिपोऽभवत् आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलं चापहृतं तत्रापि स्वपुरे स्थितः ततो मृगया व्याजेन हृतस्वां यस्य भूपतिः एकाकी हयमारुह्य जगामगहनं वनं स तत्राश्रममद्राक्षी द्विजवर्यः समेधसः प्रशान्तश्वापदाकीर्णं मुनिशिष्योपशोभितं तस्थौ किञ्चित् सकालं च मुनिना तेन सत्कृतः इतश्चेतश्च विचरन् तस्मिन् मुनिवराश्रमे सोचिन्तयत्तदा तत्र ममत्वा कृष्णमानसः मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मद्भृत्यैस्तैरसद्वृत्तैर्धर्मतः पाल्यतेन वा न जाने स प्रधानो मे शूरो हस्ति सदा मदः मम वैरिवशं यातः कान् भोगानुपलप्स्यते ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिं ध्रुवन्त्येद्य कुर्वन्त्यन्यमहीभृताम् असम्यग्व्ययशीलैः सैः कुर्वद्भिः सततं व्ययं सञ्चितः सोऽति दुःखेन क्षयं कोशो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्शसः सपृष्टस्तेन कस्त्वं भो हेतुश्चागमनेऽत्र कः सशोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे इत्याकर्ण्यवचस्तस्य भूपतेः प्रणयोदितं प्रत्युवाच स तं वैश्यः प्रश्रयाभनतो नृपं वैश्य उवाच समाधिर्नाम वैश्योऽहमुत्पन्नो धनिनाङ्कुले पुत्रदारैर्निरस्तश्च धनलोभादसाधुभिः विहीनस्वजनैर्दारैर्पुत्रैरादाय मे धनं वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहन्न वेद्मि पुत्राणां कुशलाकुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः किन्नु तेषां गृहे क्षेममक्षेमं किन्नु साम्प्रतं कथन्ते किन्नु सद्वृत्ता दुर्वृत्ताः किन्नु मे सुताः राजोवाच यैर्निरस्तो भवान् लुब्धैः पुत्रदाराधिभिर्दनैः तेषु किं भवतः स्नेहमनुबध्नाति मानसं वैश्य उवाच एवमेतद्यथा प्राह भवानस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः यैः सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः पतिस्वजनहार्दं च हार्दितेष्वेव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेमप्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे विश्वासौ दौर्मनस्यञ्च जायते करोमि किं यन्न मनस्तेष्वप्रीतिषु निष्ठुरं मार्कण्डेय उवाच ततस्तौ सहितौ विप्रतं मुनिं समुपस्थितौ समाधिर्नाम वैश्योऽसौ सज पार्थिवसत्तमः कृत्वा तुतौ यथा न्यायं यथार्हं तेन संविदम् उपविष्टौ कथाः काश्चिच्चक्रतुर्वैश्यपार्थिवौ राजोवाच भगवन् त्वामहं प्रष्टुम् इच्छाम्येकं वदस्व तत् दुःखाय यन्मे मनसः स्वचित्तायत्ततां विना मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तमा अयं च निगृतः पुत्रैर्दारैर्भृत्यैस्तथोर्जितः स्वजनेन च सन्त्यक्तस्तेषु हार्दी तथाप्यति एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ दृष्टदोषेऽपि विषये भवत्वा कृष्णमानसौ तत्किमेतन्महाभागजन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता ऋषिरुवाच
ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयाश्च महाभागयान्ति चैवं पृथक् पृथक् दिवान्धाः प्राणिनः केचिद्रात्राबन्धास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजाः सत्यं किन्तु ते न हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यस्तथोभयोः ज्ञाने विसिते पश्येतान् पतङ्गान् शाबतञ्चुषु कणमोक्षादृतान् मोहात् पीड्यमानानपि क्षुधा मानुषामनुजव्याघ्रसाभिलाषाः सुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किन्न पश्यसि तथापि ममतावर्ते मोहगर्ते निपातिताः महामायाप्रभावेन संसारस्थितिकारणं तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः महामाया हरेश्चैषा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसर्ज्यते विश्वं जगदे तच्चराचरं सैषा प्रसन्ना वरदानृणां भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवन् का हि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मा स्याच्च किन्द्विज यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भव तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्मविदां वर ऋषिरुवाच नित्यैव सा जगन्मूर्तिस्तया सर्वमिदं ततं तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थमाविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते योगनिद्रां यदा विष्णुर्जगत्ये कार्णवीकृते आस्तीर्यशेषमभजत्कल्पान्ते भगवान् प्रभुः तदा द्वावसरौ घोरौ विख्यातौ मधुकैटभौ विष्णुकर्णबलोद्भूतौ हन्तुं ब्रह्माणमुद्यतौ सनाभिकमले विष्णो स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरौ चोग्रौ प्रसुप्तं च जनार्दनं तुष्टावयोगनिद्रां तमेकाग्रहृदयस्थितः विबोधनार्थाय हरेर्हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोरतुलां तेजसः प्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं हिमषट्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या जानोच्चार विशेषतः त्वमेव संध्या सावित्री त्वं देवी जननी परा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवि त्वमत्स्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महेश्वरी प्रकृतिस्त्वं च सर्वस्य गुणत्रयविभागिनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरी त्वं हरिस्त्वं बुद्धिर्बोधलक्षणा लज्जापुष्टिस्तथा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च खड्गिनी शूलिनी घोरागदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणभुषुण्डी परिघायुधा सौम्या सौम्यतरा शेषसौम्येभ्यस्त्वति सुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद्वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे मया यया त्वया जगत्स्रष्टा जगत्पात्यत्तियो जगत् सोऽपि निद्रावशं नीतः कस्त्वां स्तोतु महेश्वरः विष्णुशरीरग्रहणमहमीशान एव च कारितास्ते यतोतस्त्वां कस्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावैस्त्वैरुदारैर्देवि संस्तुता मोहयैतौ दुराधर्षावसरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ ऋषिरुवाच एवं स्तुता तथा देवी तामसी तत्र वेधसा विष्णोः प्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्रास्य नासिका बाहुर्हृदयेभ्यस्तथो रसः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दनः एकार्णवेः शयनात् ततः सददृशे च तौ मधुकैटभौ दुरात्मानौ अतिवीर्यौ पराक्रमौ क्रोधरक्ते क्षणावत्तुं ब्रह्माणं जनितोद्यमौ समुत्थाय ततस्ताभ्यायुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः तावप्यतिबलोन्मत्तौ
महामाया विमोहितौ उक्तवन्तौ वरोस्मत्तो व्रियतामिति केशवं श्रीभगवानुवाच भवेतामद्यते तुष्टौ मम वध्यावुभावपि किमन्येन वरेणात्र एतावद्धिवृतं मया ऋषिरुवाच वञ्चिताभ्यामिति तथा सर्वमापोमयं जगत् विलोक्यताभ्यां गदितो भगवान् कमलेक्षणः आवाञ्जहिन यत्रोर्वीसलिलेन परिप्लुता ऋषिरुवाच तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ने जघने शरसीतयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भोजशृणु ते ऐं ॐ इति श्रीमार्कण्डेयपुराणे सूर्यसावर्णिके मन्वन्तरे देवीमाहात्म्ये प्रथमः जगदम्बार्पणमस्तु। ॐ ऋषिरुवाच देव्याहते तत्र महासुरेन्द्रेस्येन्द्रासुरावह्नि पुरोगमास्तां कात्यायनीं तुष्टुवृष्टुलाभाद्विकासिवक्त्राब्जविकासिताशाः देवि प्रसन्नार्तिहरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवि चराचरस्य आधारभूता जगतस्त्वमेका महीस्वरूपेण यतस्थितासि अपां स्वरूपस्थितया त्वयि तदाप्यायसे कृत्स्नबलङ्घ्यवीर्ये त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेतत्त्वं वै प्रसन्नाभविमुक्तिहेतुः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बजै तत्काते स्तुतिसव्यपरा परोक्तिः सर्वभूता यदा देवि भुक्तिमुक्तिप्रदायिनी त्वं स्तुतास्तुतयेका वा भवन्ति परमोक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्तदे देवि नारायणि नमोऽस्तुते कलाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्योपरतौ शक्ते नारायणि नमोऽस्तुते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तुते सृष्टिस्थितिविनाशानां शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणि नमोऽस्तुते शरणागतदीनार्थपरित्राणपरायणे सर्वस्यार्तिहरे देवि नारायणि नमोऽस्तुते हंसयुक्तविमानस्थे ब्रह्माणि रूपधारिणि कौशाम्भः देवि नारायणि नमोऽस्तुते त्रिशूलचन्द्राहिधरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणि नमोऽस्तुते मयूरकुक्कुटवृते महाशक्तिधरे नघे कौमारी रूपसंस्थाने नारायणि नमोऽस्तुते शङ्खचक्रगदाशार्ङ्गगृहीत परमायुधे प्रसीद वैष्णवी रूपे नारायणि नमोऽस्तुते गृहीतोग्रमहाचक्रे दंष्ट्रोद्धृतवसुन्धरे वाराहरूपिणि शिवे नारायणि नमोऽस्तुते नृसिंहरूपेणोग्रेण हन्तुं दैत्यान् कृतोद्यमे त्रैलोक्यत्राणसहिते नारायणि नमोऽस्तुते किरीटिनि महावज्रे सहस्रनयनोज्ज्वले वृत्रप्राणहरे चेन्द्रि नारायणि नमोऽस्तुते शिवदूतीस्वरूपेण हतदैत्यमहाबले घोररूपे महाराभे नारायणि नमोऽस्तुते दंष्ट्राकराळवदने शिरोमाला विभूषणे चामुण्डे मुण्डमथने नारायणि नमोऽस्तुते लक्ष्मीलज्जे महाविद्ये श्रद्धे पुष्टिस्वधे ध्रुवे महारात्रि महामाघे नारायणि नमोऽस्तुते मेधे सरस्वतिवरे भूतिभाभ्रवितामसि नियते त्वं प्रसीदेशे नारायणि नमोऽस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहिनो देवि दुर्गे देवि नमोऽस्तुते एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनि नमोऽस्तुते ज्वालाकराळमत्युग्रमशेषासुरसूदनं त्रिशूलं पातु नो भीतेर्भद्रकाली नमोऽस्तुते हिनस्ति दैत्यतेजांसि स्वनेनापूर्यजा जगत् सा घण्टा पातु नो देवि पापेभ्यो नः सुतानि वा असुरासृग्वसा पङ्कचर्चितस्ते करोज्ज्वलः शुभाय खड्गो भवतु चण्डिके त्वान्नता वयं रोगानशेषानपहंसि तुष्टार्ष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानान्न विपन्ननानां त्वामाश्रिताह्याश्रयतां प्रयान्ति एतत्कृतं यत्कदनं त्वयाद्यधर्मद्विषां देवि महासुराणां रूपैरनैकैर्बहुधात्ममूर्तिं कृत्वा अम्बिके तत्प्रकरोति कान्या विद्यासु शास्त्रेषु विवेकदीपेष्वाद्येषु वाक्येषु च कात्वदन्या मम
मत्वगर्तेति महान्धकारे बिभ्रामयत्येतदतीव विश्वं रक्षांसि यत्रोग्रविशाश्च नागा यत्रारयोदस्य बलानि यत्र दावानलो यत्र तथाब्धिमध्ये तत्र स्थिता त्वं परिभासि विश्वं विश्वेश्वरी त्वं परिभासि विश्वं विश्वात्मिकाधारयसीह विश्वं विश्वेशवन्द्या भवती भवन्ति विश्वाश्रयाये त्वयि भक्तिनम्राः देवि प्रसीद परिपालय नोरिभीतेर्नित्यं गधासुरवधादधुनैव सद्यः पापानि सर्वजगतां प्रशमन्नजाशु उत्पातपाकजनितांश्च महोपसर्गान् प्रणतानां प्रसीद त्वं देवि विश्वार्तिहारिणी त्रैलोक्यवासिनामीड्ये लोकानां वरदा भव देव्युवाच वरदाहं सुरगणा वरञ्जन्मनसेच्छथ तं वृणध्वं प्रयच्छामि जगतामुपकारकं देवा ऊचुः सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेतत्त्वया कार्यमस्मद्वैरिविनाशनं देव्युवाच वैवस्वतेऽन्तरे प्राप्तेष्टाविंशतितमे युगे शुम्भो निशुम्भश्चैवान्या उत्पत्स्येते महासरौ नन्दगोपगृहे जाता यशोदा गर्भसम्भवा ततस्तौ नाशयिष्यामि विन्ध्याचलनिवासिनी पुनरप्यति रौद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्यामि वै प्रचित्तांश्च दानवान् भक्षयन्त्याश्च तानुग्रान् वै प्रचित्तान् महासुरान् रक्तादन्ता भविष्यन्ति दाडिमी कुसुमोपमाः ततो मां देवताः स्वर्गे मर्त्यलोके च मानवाः स्तुवन्तो व्याहरिष्यन्ति सततं रक्तदन्तिकाम् भूयश्च शतवार्षिक्यामनावृष्ट्या मनंभसी मुनिभिः संस्तुता भूमौ सम्भविष्यां यजो निज ततश्शतेन नेत्राणां निरीक्षिष्यामि यन्मुनीन् कीर्तयिष्यन्ति मनुजाः शताक्षीमिति मां ततः ततोऽहमखिलं लोकमात्मदेहसमुद्भवैः भरिष्यामि शराः शाकैरावृष्टेः प्राणधारकैः शाकम्भरीति विख्यातं तदा यास्याम्यहं भुवि तत्रैव च वधिष्यामि दुर्गमाख्यं महासुरं दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति पुनश्चाहं यदा भीमं रूपं कृत्वा हिमाचले रक्षांसि भक्षयिष्यामि मुनीनां त्राणकारणात् तदा मां मुनयः सर्वे स्तोष्यन्त्यानम्रमूर्तयः भीमादेवीति विख्यातं तन्मे नाम भविष्यति यदा रुणाख्यस्त्रैलोक्ये महाबाधां करिष्यति तदाहं भ्रामरं रूपं कृत्वा सङ्ख्येय षट्पदं त्रैलोक्यस्य हितार्थाय वधिष्यामि महासुरं भ्रामरीति च मां लोकास्तदा स्तोष्यन्ति सर्वतः इत्थं यदा यदा बाधा दानवोत्था भविष्यति तदा तदावतीर्याहं करिष्यामि यरिसंक्षयं श्रीमार्कण्डेयपुराणे सूर्यसावर्णिके मन्वन्तरे देवीमाहात्म्ये नारायणी स्तुतिर्नाम एकादशोऽध्यायः जगदम्बार्पणमस्तु। ॐ ऋषिरुवाच एतत्ते कथितं भूपदेवी माहात्म्यमुत्तमम् एवं प्रभावा सा देवी ययेदन्धार्यते जगत् विद्या तथैव क्रियते भगवद्विष्णुमायया त्वया त्वमेष वैश्यश्च तथैवान्ये विवेकिनः मोह्यन्ते मोहिताश्चैव मोहमेष्यन्ति चापरे तामुपैहि महाराज शरणं परमेश्वरीम् आराधिता सैव नृणां भोगस्वर्गापवर्गदा मार्कण्डेय उवाच इति तस्य वचः श्रुत्वा सुरथः स नराधिपः प्रणिपत्य महाभागं तं ऋषिं शंसितव्रतं निर्विण्णोतिममत्वेन राज्यापहरणेन च जगाम सद्यस्तपसे स च वैश्यो महामुने सन्दर्शनार्थमम्बाजानदीपुलिनसंस्थितः स च वैश्यस्तपस्तेपे देवी सूक्तं परं जपन् तौ तस्मिन् पुलिने देव्याः कृत्वा मूर्तिं महीमयीम् अर्हणाञ्चक्रतुस्तस्याः पुष्पधूपाग्नितर्पणैः निराहारौ यथाहारौ तन्मनस्कौ समाहितौ ददतुस्तौ बलिञ्चैव न जगात्रासृगक्षितम् एवं समाराधयतोस्त्रिभिर्वर्षैर्यथात्मनोः परितुष्टा जगद्धात्री प्रत्यक्षं प्राह चण्डिका देव्युवाच यत्प्रार्थ्यते त्वया भूपत्वया च कुलनन्दन मत्तस्तत्प्राप्यतां सर्वं परितुष्टा ददामि तत् श्रीमार्कण्डेय उवाच ततो वव्रे नृपो राज्यमविभ्रंश्यन्यजन्मनि अत्रैव च निजं राज्यं हतशत्रुबलं बलात् सोऽपि वैश्यस्ततो ज्ञानं वव्रे निर्विण्डमानसः ममेत्यहमिति प्राज्ञः सङ्गविच्युतिकारकं देव्युवाच स्वल्पैरहोभिर्नृपते स्वं राज्यं प्राप्स्यते भवान् हत्वा रिपूनस्खलितं तव तत्र भविष्यति मृतश्च भूयः सम्प्राप्य जन्मदेवाद्विवस्वतः सावर्णिको मनुर्नाम भवान् भुवि भविष्यति वैश्यवर्यत्वया यस्य वरस्मत्तोऽभिवाञ्छितः तं प्रयच्छामि संसिद्ध्यै तव ज्ञानं भविष्यति
మార్కండేయ ఉవాచ ఇతి దత్వా తయోర్దేవీ యథాభిలషితం వరం బభూవాంతర్హితా సద్యో భక్త్యా తాభ్యామభిష్టుత ఏవం దేవ్యా వరం లబ్ధ్వా సురథః క్షత్రియర్షభः సూర్యాజ్జన్మ సమాసాద్య సావర్ణిర్భవితా మనుః ఇతి దత్వా తయోర్దేవీ యథాభిలషితం వరం బభూవాంతర్హితా సద్యో భక్త్యా తాభ్యామభిష్టుత ఏవం దేవ్యా వరం లబ్ధ్వా సురథః క్షత్రియర్షభः సూర్యాజ్జన్మ సమాసాద్య సావర్ణిర్భవితా మనుః క్లీం ఓం ఇది శ్రీమార్కండేయ పురాణే సూర్యసావర్ణికే మన్వంతరే దేవీ మాహాత్మ్యే సురథవైశ్యయోర్వరప్రదానం నామ త్రయోదశోऽధ్యాయः జగదంబార్పణమస్తు।